कविं पुराणमनुशासितारम् अणोरणीयां समनुस्मरेद्यः। सर्वस्य धातारमचिन्त्यरूपम् आदित्यवर्णं तमसः परस्तात्। कविं पुराणम् अनुशासितारम् अणोः अणीयांसम् अनुस्मरेत् यः। सर्वस्य धातारम् अचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात्। कविं पुराणमनुशासितारम्। कविं पुराणमनुशासितारम् अणोरणीयां समनुस्मरेद्यः। अणोरणीयां समनुस्मरेद्यः। सर्वस्य धातारमचिन्त्यरूपम्। सर्वस्य धातारमचिन्त्यरूपम् आदित्यवर्णं तमसः परस्तात्। आदित्यवर्णं तमसः परस्तात्। कविं पुराणमनुशासितारमणोरणीयां समनुस्मरेद्यः। कविं पुराणमनुशासितारमणोरणीयां समनुस्मरेद्यः। सर्वस्य धातारमचिन्त्यरूपमादित्यवर्णं तमसः परस्तात्। सर्वस्य धातारमचिन्त्यरूपमादित्यवर्णं तमसः परस्तात्। कविं पुराणमनुशासितारमणोरणीयां समनुस्मरेद्यः। कविं पुराणमनुशासितारमणोरणीयां समनुस्मरेद्यः। सर्वस्य धातारमचिन्त्यरूपमादित्यवर्णं तमसः परस्तात्। सर्वस्य धातारमचिन्त्यरूपमादित्यवर्णं तमसः परस्तात्। कविं पुराणमनुशासितारमणोरणीयां समनुस्मरेद्यः। सर्वस्य धातारमचिन्त्यरूपमादित्यवर्णं तमसः परस्तात्। कविं पुराणमनुशासितारमणोरणीयां समनुस्मरेद्यः। सर्वस्य धातारमचिन्त्यरूपमादित्यवर्णं तमसः परस्तात्।